नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं मार्कण्डेय महापुराणस्य विषये पठामः। तत्र तावत् सर्वे भवन्तः जानन्ति यत् मार्कण्डेय महापुराणं भगवता व्यासेन एव विरचितम्। अष्टादश महापुराणेषु मार्कण्डेय महापुराणं सप्तम महापुराणं भवति। मत्स्य महापुराणानुसारं पक्षिधर्मार्थादिना वर्णनं मार्कण्डेय महापुराणे वर्णितमस्ति। पक्षिणः उद्दिश्य मुनिः मार्कण्डेयः यत्र प्रश्नम् अकरोत् तत्पुराणस्य नाम मार्कण्डेय महापुराणं भवति। मार्कण्डेय महापुराणस्य वक्ता मार्कण्डेयः भवति इति मत्स्य महापुराणम् अङ्गीकरोति। मार्कण्डेय महापुराणस्य श्रोता पक्षी इत्युक्ते शकुनः भवति। मार्कण्डेय महापुराणे 9,000 इत्युक्ते 9,000 श्लोकाः सन्ति इति मत्स्य नारदीय ब्रह्मवैवर्त श्रीमद्भागवत महापुराणानि अङ्गीकुर्वन्ति। इदानीं मार्कण्डेय महापुराणे 900 इत्युक्ते 6,900 श्लोकाः उपलभ्यन्ते। मार्कण्डेय महापुराणे 37 इत्युक्ते 137 अध्यायाः वर्तन्ते। मार्कण्डेय महापुराणस्य वर्ण्य विषयेषु प्रमुख विषयाः दुर्गा सप्तशती भवति। मार्कण्डेय महापुराणे देव्याः दुर्गायाः चरित्रं चित्रितमस्ति। मधुकैटभ चण्डमुण्ड शुम्भनिशुम्भान् राक्षसान् देवी दुर्गा अहनत् इत्युक्ते मारितवती। मार्कण्डेय महापुराणे 870 इत्युक्ते 78 अध्यायतः आरभ्य 90 अध्यायम् इत्युक्ते 90 यावत् नाम 78 अध्यायतः 90 अध्यायेषु देवी दुर्गायाः चरित्रं चित्रितं वर्तते। मार्कण्डेय महापुराणे सती नारी मदालसायाः चरित्रं चित्रितम् अस्ति। मदालसायाः 4 पुत्राः आसन्। मदालसा पुत्रेभ्यः वैराग्यस्य उपदेशम् अददात्। मदालसायाः 4th पुत्रस्य नाम अलर्कः आसीत्। धर्म नाम्ना कस्यचित् पक्षिणः जन्मवृत्तान्तः मार्कण्डेय महापुराणे आलोचितः अस्ति। बलदेव यात्रा मार्कण्डेय महापुराणे वर्णिता अस्ति। द्रौपद्याख्यानं मार्कण्डेय महापुराणे आलोचितम्। हरिश्चन्द्र चरित्रं मार्कण्डेय महापुराणे वर्णितम्। आदिवक युद्धवृत्तान्तः मार्कण्डेय महापुराणे
एव आलोचितः। कार्तवीर्याख्यानं मार्कण्डेय महापुराणे चर्चितम्। मदालसोपाख्यानं मार्कण्डेय महापुराणे वर्तते। अलर्कचरितं मार्कण्डेय महापुराणे एव वर्णितम्। आदिशक्ति वर्णना मार्कण्डेय महापुराणे कृता अस्ति। महाकाली, महालक्ष्मी, महासरस्वती इत्यासां तिसॄणां देवीनां वर्णना मार्कण्डेय महापुराणे विहिता। सूर्योत्पत्ति वर्णना मार्कण्डेय महापुराणे विद्यते। खनित्र चरित्रं मार्कण्डेय महापुराणे एव अस्ति। अविखित चरितं मार्कण्डेय महापुराणे अपि आलोचितम्। मरुत्, करन्धम, नाभाग चरितानि मार्कण्डेय महापुराणे वर्णितानि सन्ति। मार्कण्डेय महापुराणे मन्वन्तराणां वर्णना विस्तारेण कृता। 69तः 80 अध्यायेषु इयं वर्णना वर्तते। उत्तममनोः चरित्रं मार्कण्डेय महापुराणे अस्ति। अलर्काय राजधर्मस्य उपदेशं दत्तात्रेयः उपादिशत्। मार्कण्डेय महापुराणे वर्णितेषु भौगोलिक विषयेषु गोदावरीतीर भूमिवर्णना अत्युत्तमा वर्तते। कल्पतरुकारः मार्कण्डेय महापुराणाद् योगदर्शन विषयकान् 20 इत्युक्ते 120 श्लोकान् एव उद्धरत्। अपरार्कः योग विषयकान् 85 इत्युक्ते 85 श्लोकान् मार्कण्डेय महापुराणात् एव आनयत्। मार्कण्डेय महापुराणं गुप्तकाले रचितमासीत्। मार्कण्डेय महापुराणस्य रचनास्थानस्य नाम गोदावरीतीरम् इत्युक्ते आन्ध्रप्रदेशः भवति इति ज्ञायते। अद्य मार्कण्डेय महापुराणस्य विषये वयम् आलोचनां कृतवन्तः। श्वः वायुमहापुराणस्य विषये आलोचनां विधास्यामः। अस्मात् सर्वेभ्यः धन्यवादाः। नमो नमः।